श्री आदित्य हृदय स्तोत्र विनियोग ओमस्य आदित्य हृदय स्तोत्रस्य अगस्त्य ऋषिः अनुष्टुप् छन्दः आदित्य हृदय भूतो भगवान् ब्रह्मा देवता निरस्ताशेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुं भ्यागतो रणम् उपगम्याब्रवीद रामम् अगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरेण वत्स स्मरे विजयिष्यसे आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यं क्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूज्यस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हयस तेजस्वी रश्मिभावनः एष देवासुरगणां लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महीन्द्रो धनदः कालो यमः सोमो हयपाम्पतिः पितरो वस्वः साध्या अश्विनो मरुतो मनुः वायुर्वहिनः प्रजः प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् सुवर्णसदृशो भानुर्हिन्यरेता दिवाकरः हरिदस्वः सहस्राची सप्तसप्तिर्मरीचिमा तिमिरो नमथनः शम्भुस्त्वष्टा मार्तण्डको अंशुमान् हिरण्यगर्भः शिशिरस्तपनो अहस्करो रविः अग्निगर्भो अदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथ स्मो भेदी ऋग्यजुः साम्पार्गः घनवृष्टिरपां मित्रो विन्ध्यवीथिपलङ्गमः आतपीमण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रह ताराणां दीपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः
तमोघनाय हिमघनाय शत्रुघ्नायामितात्मने कृतघ्नघनाय देवाय ज्योतिषां नमः। तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयते शवैभूतं तमेव सृजति प्रभुः पायते सतपतेश वर्षतेश गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परं प्रभुः येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिना वसीदति राघव पूजयश्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यति अस्मिन् क्षणो महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततो अगस्त्यो जगाम स यथागतम् एतत् श्रुत्वा महातेजा नष्टशोकोऽभवत् तदा धार्यामास सुप्रीतो राघवः प्रयतात्मा आदित्यं प्रेक्ष्य जप्त्वेदं परं हर्षं वाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थे समुपागमत् सर्वयत्नेन महता वृतस्तस्य वधेऽभवत् अथ रविर्वदनिरीक्ष्य रामम् उदितमनः परमं प्ररिष्यमाणः निशिचरपति संक्षयं विदित्वा सुरगणमध्यगतो वचस्त्ववरेति श्री आदित्य हृदयं स्तोत्रं सम्पूर्णम्।